संस्कृतं चिरं गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयम् लसति यत्र भवभयापहारि मुनिभिरार्जितं कीर्तिरार्जिता यस्य प्रणयनात् व्यास भास कालिदास बाण मुख्य कविभिः स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तका हि वाक्षु यस्य वीक्ष्य मधुरतां यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरां जयतु संस्कृतं संस्कृतेस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच्च मनुकुलम् जयतु संस्कृतं जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु मनुकुलम्। हरे कृष्णा। हरे कृष्णा। नमस्ते। गणेशोत्सवस्य शुभाशयाः। बालकः बालकस्य, उत्सवः उत्सवस्य। गणेशोत्सवः गणेशोत्सवस्य। गणेशोत्सवस्य शुभाशयाः। बालकः अस्ति, बालकः अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्च बालकाः सन्ति। चषकः अस्ति, चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, पञ्च चषकाः सन्ति। पुत्रः अस्ति, पुत्रः अस्ति, वदन्तु कृपया। पुत्रः अस्ति, पुत्रद्वयम् अस्ति, पुत्रत्रयम् अस्ति, पुत्रचतुष्टयम् अस्ति, पञ्च पुत्राः सन्ति। उत्तमं। बालकः अस्ति, बालकः अस्ति, बालकः द्वयम् अस्ति, बालकः त्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्च बालकाः सन्ति। उत्तमं। गायत्री भगिनी एकवारं वदतु। चषकः अस्ति, चषकः अस्ति, चषकद्वयम् अस्ति, चषकत्रयम् अस्ति, चषकचतुष्टयम् अस्ति, पञ्च चषकाः सन्ति। बालकः अस्ति, बालकः अस्ति, बालकद्वयम् अस्ति, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्च बालकाः सन्ति। उत्तमं। शर्मिला भगिनी। स्यूतः अस्ति, स्यूतः अस्ति, स्यूतः द्वयं एकवारम् अहं वदामि, पुनः वदतु। स्यूतः अस्ति, स्यूतः अस्ति, स्यूतद्वयम् अस्ति, स्यूतद्वयम् अस्ति, स्यूतत्रयम् अस्ति, स्यूतत्रयम् अस्ति, स्यूतचतुष्टयम् अस्ति, स्यूतचतुष्टयम् अस्ति, पञ्चस्यूताः सन्ति। पञ्चस्यूताः सन्ति। पुनः स्यूतः अस्ति, स्यूतः अस्ति, स्यूतः द्वयम् अस्ति, स्यूतद्वयम्, स्यूतः द्वयम् अस्ति, स्यूतद्वयम्, स्यूतद्वयम् अस्ति, स्यूतत्रयम् अस्ति, स्यूतचतुष्टयम् अस्ति, पञ्च स्यूताः सन्ति। उत्तमं। बालकः अस्ति, बालकः अस्ति, बालकद्वयम् अस्ति, उत्तमं, बालकत्रयम् अस्ति, बालकचतुष्टयम् अस्ति, पञ्च बालकाः सन्ति। उत्तमं भगिनी, धन्यवादः।
अत्र समस्तपदं भवति बालकद्वयं बालकत्रयम् एकमेव पदं भवति अस्तु सम्यक् उत्तमम् अन्य कः वदति माधवदास प्रभुजी वदति वा प्रयत्नं करोति वा बालकः अस्ति हरे कृष्ण हरे कृष्ण प्रभुजी बालकः अस्ति बालकः अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकः चतुष्टयम् अस्ति पञ्च बालकाः सन्ति अहं वदामि भवान् अपि वदतु बालकः अस्ति बालकः अस्ति बालकद्वयम् अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकत्रयम् अस्ति बालकत्रयम् अस्ति बालकत्रयम् अस्ति बालकचतुष्टयम् अस्ति बालकचतुष्टयम् अस्ति पञ्चबालकाः सन्ति पञ्च बालकाः सन्ति चषकः अस्ति चषकः अस्ति चषकः द्वयम् अस्ति चषकत्रयम् अस्ति चषकचतुष्टयम् अस्ति पञ्च चषकाः सन्ति उत्तमम् जनकराज दास प्रभुजी अस्ति वा आं माताजि वदतु बालकः अस्ति बालकः अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकचतुष्टयम् अस्ति पञ्च बालकाः सन्ति उत्तमम् वर्षा भगिनी वनवालीदास प्रभुजी भक्ति भगिनी अन्य कोऽपि वक्तुम् इच्छति चेत् कृपया अन्म्यूट् करोतु वदतु अस्तु द्वयं त्रयं चतुष्टयं बालकः अस्ति बालकद्वयम् अस्ति बालकत्रयम् अस्ति बालकचतुष्टयम् अस्ति पञ्चबालकाः सन्ति बालिका अस्ति वदन्तु अन्म्यूट् कुर्वन्तु बालिका अस्ति बालिका अस्ति बालिकाद्वयम् अस्ति बालिकात्रयम् अस्ति बालिकाचतुष्टयम् अस्ति पञ्च बालिकाः सन्ति मापिका अस्ति मापिका अस्ति मापिकात्रयम् अस्ति मापिका चतुष्टयम् अस्ति पञ्च मापिकाः सन्ति उत्तमं शर्मिला भगिनी महिला अस्ति महिला अस्ति महिलाद्वयम् अस्ति महिलात्रयम् अस्ति महिलाचतुष्टयम् अस्ति पञ्च महिलाः सन्ति उत्तमं भगिनी गायत्री भगिनी बालिका अस्ति बालिका अस्ति बालिकाद्वयम् अस्ति बालिकात्रयम् अस्ति बालिकाचतुष्टयम् अस्ति पञ्च बालिकाः सन्ति माधवदास प्रभुजी स्थालिका अस्ति स्थालिकाः अस्ति स्थालिका अस्ति द्वयं स्थालिकाद्वयम् अस्ति स्थालिकात्रयम् अस्ति स्थालिकाचतुष्टयम् अस्ति पञ्च स्थालिकाः सन्ति पेटिका अस्ति पेटिका अस्ति पेटिकाद्वयम् अस्ति पेटिकात्रयम् अस्ति पेटिकाचतुष्टयम् अस्ति पञ्च पेटिकायाः सन्ति पुनः पञ्च पेटिकायाः सन्ति बालिका बालिकाः बालिका बालिकाः पेटिका पेटिकाः सन्ति पञ्च पेटिकाः सन्ति उत्तमं धन्यवादः जनकराज दास प्रभुजी बालिका बालिका अस्ति बालिका अस्ति बालिकाद्वयम् अस्ति बालिकात्रयम् अस्ति बालिकाचतुष्टयम् अस्ति पञ्च बालिकाः सन्ति उत्तमं डिम्पल भगिनी महिला महिला अस्ति महिला अस्ति महिलाद्वयम् अस्ति महिलात्रयम् अस्ति महिलाचतुष्टयम् अस्ति पञ्च महिलाः सन्ति उत्तमं शर्मिला भगिनी कूपी अस्ति कूपी अस्ति कूपी द्वयम् अस्ति कूपी त्रयम् अस्ति कूपी चतुष्टयम् अस्ति पञ्च कूप्याः सन्ति
पञ्च कुप्यः कूप्यः कुप्यः कुप्यः सन्ति कूप्याः अर्थः भिन्नः कूप्याः नाम बिस्लरी कूप्यः कुप्यः सम्यक् वा? पञ्च कुप्यः सन्ति लेखनी पञ्च लेखन्यः सन्ति उत्तमं धन्यवादः माधवदास वदतु अङ्कनी अस्ति अंकनी अस्ति द्वयम् अंकनी द्वयम् अस्ति अंकनी त्रयम् अस्ति अंकनी चतुष्टयम् अस्ति पंच अंकन्यः सन्ति जनकराजदास प्रभुजी जननी अस्ति जननी अस्ति जननी द्वयमस्ति जननी त्रयमस्ति जननी चतुष्टयमस्ति पंच जनन्यः सन्ति उत्तमं गायत्री भगिनी पुत्री अस्ति पुत्री अस्ति पुत्री द्वयम् अस्ति पुत्री त्रयम् अस्ति पुत्री चतुष्टयम् अस्ति पञ्च पुत्र्यः सन्ति उत्तमं डिम्पल भगिनी नदी अस्ति नदी अस्ति नदी द्वयम् अस्ति नदी त्रयम् अस्ति नदी चतुष्टयम् अस्ति पंच नद्यः सन्ति उत्तमं पञ्च नद्यः सन्ति शर्मिला भगिनी लेखनी अस्ति लेखनी अस्ति लेखनी द्वयम् अस्ति लेखनी त्रयम् अस्ति लेखनी चतुष्टयम् अस्ति पंच लेखन्यः सन्ति उत्तमं सम्यक् पुस्तकम् अस्ति पुस्तकम् अस्ति पुस्तकद्वयम् अस्ति पुस्तकत्रयम् अस्ति पुस्तकचतुष्टयम् अस्ति पंच पुस्तकानि सन्ति फलम् अस्ति फलम् अस्ति फलम् अस्ति द्वयम् अस्ति फलं द्वयम् द्वयम् अस्ति फलद्वयम् अस्ति फलद्वयम् फलद्वयम् फलद्वयमस्ति अस्ति फलत्रयमस्ति चतुष्टयम् पंचफलानि अस्ति सन्ति पंच फलानि सन्ति उत्तमं सम्यक् पुष्पम् अस्ति पुष्पम् पुष्पमस्ति पुष्पमस्ति द्वयमस्ति पुष्पत्रयम् पुष्पद्वयम् अस्ति पुष्पत्रयम् अस्ति चतुष्टयम् अस्ति पंच पुष्पाणि सन्ति पुष्पाणि सन्ति सम्यक् उत्तमं जनकराजदास प्रभुजी यानम् अस्ति यानम् अस्ति यानद्वयमस्ति यानत्रयमस्ति यानचतुष्टयमस्ति पंचयानानि सन्ति उत्तमं माधवदास प्रभुजी पुस्तकम् अस्ति पुस्तकम् अस्ति पुस्तकद्वयम् अस्ति पुस्तकत्रयम् अस्ति पुस्तकचतुष्टयम् अस्ति पंच पुस्तकानि सन्ति शर्मिला भगिनी फलम् अस्ति फलम् अस्ति फलद्वयम् अस्ति फलत्रयम् अस्ति फलचतुष्टयम् अस्ति पंच फलानि सन्ति उत्तमं डिम्पल भगिनी पुस्तकम् अस्ति पुस्तकम् अस्ति पुस्तकद्वयम् अस्ति पुस्तकत्रयम् अस्ति पुस्तकचतुष्टयम् अस्ति पंच पुस्तकानि सन्ति उत्तमं गायत्री भगिनी फलम् अस्ति फलम् अस्ति फलद्वयम् अस्ति फलत्रयम् अस्ति फलचतुष्टयम् अस्ति पंच फलानि सन्ति उत्तमं द्वयं त्रयं चतुष्टयं स्पष्टं सम्यक् लेखनी अस्ति हस्तः अस्ति लेखनी हस्ते अस्ति लेखनी कुत्र अस्ति लेखनी हस्ते अस्ति चमसः चषके अस्ति चमसः कुत्र अस्ति चमसः चषके अस्ति चमसः चषके अस्ति हस्तः हस्ते चषकः चषके आसन्दः आसन्दः आसन्दे आसन्दे आसन्दः आसन्दे कंसः कंसः कंसे स्यूतः
स्यूतः स्यूतः स्यूते धनस्यूतः धनस्यूतः धनस्यूते चमसः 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 चमसे दीपः दीपः दीपे घटः घटः घटे विद्यालयः विद्यालयः विद्यालये कार्यालयः कार्यालयः कार्यालये ग्रन्थालयः ग्रन्थालयः ग्रन्थालये देवालयः देवालये चिकित्सालयः चिकित्सालयः चिकित्सालये वित्तकोशः वित्तकोशः वित्तकोशे आपणः आपणः आपणे देशः देशः देशे ग्रामः ग्रामे वृक्षः वृक्षः वृक्षे बालकः बालकः बालके जनकः जनकः जनके पुस्तकं पुस्तकं पुस्तके पत्रं पत्रं पत्रे चित्रं चित्रं चित्रे विमानं विमाने कार्यानं कार्यानं याने रेल्यानं रेलयानं बसयानं बसयाने गृहं गृहे मन्दिरं मन्दिरे नगरं नगरं वनं वने क्रीडाङ्गणं क्रीडाङ्गणे सम्यक् बालकः क्रीडति क्रिकेट् क्रीडति क्रीडाङ्गणं बालकः क्रीडाङ्गणे क्रीडति सम्यक् बालिका बालिकायां कपाटिका कपाटिका कपाटिकायां पेटिका पेटिका पेटिकायां स्थालिका स्थालिका स्थालिकायां कपाटिका कपाटिका कपाटिकायां पीठिका पेटिका पेटिकायां वाटिका वाटिका वाटिकायां अयोध्या अयोध्या अयोध्यायां पाकशाला पाठशाला पाठशालायां पाठशाला पाठशाला पाठशालायां बालिका बालिका बालिकायां महिला महिलायां कूप्यां नदी नद्यां लेखनी लेखन्याम् अंकनी अंकन्याम् घटी घट्यां नर्तकी नर्तक्यां दर्वी दर्व्यां द्रोणी द्रोण्यां काश्यां देहल्यां दूरवाण्यां जनन्यां कूप्यां घटी घट्यां सम्यक् उत्तमं स्पष्टं बालकः बालके पुस्तकं पुस्तके बालिका बालिकायां जननी जनन्याम् अस्तु बालकः विद्यालये अस्ति बालकः कुत्र अस्ति बालकः विद्यालये अस्ति बालकः विद्यालयः वाक्यं बालकः विद्यालये अस्ति बालकः कार्यालयः कार्यालये अस्ति जननी मन्दिरं जननी अस्ति मन्दिरे अस्ति जननी गृहं जननी गृहे अस्ति जनकः आपणः जनकः आपणे अस्ति जनकः ग्रन्थालयः जनकः ग्रन्थालये अस्ति जननी वित्तकोशः जननी वित्तकोशे अस्ति जननी वित्तकोशे अस्ति सहोदरः भोजनालयः सहोदरः भोजनालये अस्ति पितामहः देवालयः पितामहः देवालये अस्ति जनकः मुम्बैनगरम् जनकः मुम्बैनगरे अस्ति सिंहः वनम्
स्यूतः वने अस्ति सिंहः वने अस्ति वानरः वनं वानरः वने वने अस्ति कुञ्चिका कार्यानम् कुञ्चिका कार्याने कार्यानमे अस्ति चित्रं पुस्तकम् चित्रं पुस्तके अस्ति कथा पुस्तकम् कथा पुस्तके अस्ति पुत्रः क्रीडाङ्गणम् पुत्रः पुस्तकं क्रीडाङ्गणे क्रीडाङ्गणे अस्ति अस्ति पुत्री क्रीडाङ्गणम् पुत्री क्रीडाङ्गणे अस्ति सम्यक् बालिका बालिकायां स्थालिका स्थालिकायां भोजनं स्थालिका भोजनं स्थालिके स्थालिकायाम् अस्ति पुनः भोजनं भोजनं स्थालिकायाम् स्थालिकायाम् अस्ति अस्ति भोजनं स्थालिकायाम् अस्ति अस्ति पुष्पं स्थालिका पुष्पं स्थालिकायाम् अस्ति अस्ति फलं स्थालिका फलं स्थालिकायाम् अस्ति अस्ति दीपः स्थालिका दीपः स्थालिकायाम् अस्ति चषकः स्थालिका चषकः चषकः स्थालिकायाम् अस्ति चमसः स्थालिका चमसः चमसः स्थालिकायाम् अस्ति अस्ति सम्यक् आभरणं पेटिका आभरणं पेटिकायाम् पेटिकायाम् अस्ति धनं पेटिका धनं धनं पेटिकायाम् पेटिकायाम् अस्ति अस्ति लेखनी पेटिका लेखनी लेखनी पेटिकायाम् अस्ति अस्ति उपनेत्रं पेटिका उपनेत्रं पेटिकायाम् अस्ति वस्त्रं पेटिका वस्त्रं पेटिकायाम् अस्ति वस्त्रं कपाटिका वस्त्रं कपाटिकायाम् अस्ति पुस्तकं कपाटिका पुस्तकं कपाटिकायाम् अस्ति धनं कपाटिका धनं कपाटिकायाम् अस्ति आभरणं कपाटिका आभरणं कपाटिकायाम् अस्ति आभरणम् उत्पीठिका आभरणं पेटिकायाम् अस्ति अस्ति चषकः उत्पीठिका चषकः पेटिकायाम् अस्ति अस्ति भोजनम् उत्पीठिका भोजनं पेटिकायाम् अस्ति सम्यक् दीपः उत्पीठिका दीपः दीपिकः उत्पीठिकायाम् अस्ति जनकः वाटिका जनकः वाटिकायाम् अस्ति जननी वाटिका जननी वाटिकायाम् अस्ति पितामहः वाटिका पितामहः वाटिकायाम् अस्ति पितामही वाटिका पितामही वाटिकायाम् अस्ति पुत्रः वाटिका पुत्रः वाटिकायाम् अस्ति पुत्री वाटिका पुत्री वाटिकायाम् अस्ति वृक्षः वाटिका वृक्षः वाटिकायाम् अस्ति पुष्पं वाटिका पुष्पं वाटिकायाम् अस्ति अस्ति शुनकः वाटिका शुनकः शुनकः वाटिकायाम् अस्ति काकः वाटिका काकः वाटिकायाम् अस्ति उत्तमम् जलं नदी नदी नद्यां जलं नदी जलं नद्याम् अस्ति मीनः नदी मीनः नद्याम् नद्याम् अस्ति नौका नदी नौका नद्याम् अस्ति जलं कूपी जलं कूप्याम् अस्ति जलं दर्वी जलं दर्व्याम् अस्ति जलं द्रोणी जलं द्रोण्याम् अस्ति औषधं कूपी औषधं कूप्याम् अस्ति जनकः काशी जनकः काश्याम् अस्ति सन्देशः दूरवाणी सन्देशः दूरवाण्याम् अस्ति सम्यक् सन्देशः दूरवाण्याम् अस्ति चित्रं दूरवाणी चित्रं दूरवाण्याम् अस्ति सम्यक् उत्तमम् बालकः विद्यालये अस्ति बालकः कुत्र अस्ति बालकः बालकः विद्यालये अस्ति जनकः कार्यालये अस्ति जनकः कार्यालये अस्ति कार्यालये अस्ति प्रश्नः उत्तरं सम्यक् जननी मन्दिरे अस्ति जननी जननी कुत्र मन्दिरे जननी कुत्र अस्ति जननी मन्दिरे मन्दिरे अस्ति अस्ति जनकः वाटिकायाम् अस्ति जनकः कः कुत्र अस्ति जनकः वाटिकायाम् वाटिकायाम् अस्ति पुस्तकं स्यूते अस्ति
पुस्तकं पुस्तकं कुत्र कुत्र अस्ति अस्ति पुस्तकं पुस्तकं स्यूते अस्ति भोजनं स्थालिकायाम् अस्ति भोजनं भोजनं कुत्र कुत्र अस्ति अस्ति भोजनं स्थालिकायाम् स्थालिकायाम् अस्ति अस्ति पुस्तकं कपाटिकायाम् अस्ति पुस्तकं पुस्तकं कुत्र कुत्र अस्ति अस्ति पुस्तकं पुस्तकं कपाटिकायाम् अस्ति वाटिकायाम् अस्ति उपनेत्रम् उत्पीठिकायाम् अस्ति उपनेत्रं कुत्र कुत्र अस्ति? अस्ति उपनेत्रं उपनेत्रं उत्पीठिकायाम् अस्ति पुत्रः क्रीडाङ्गणे अस्ति पुत्रः पुत्रः कुत्र कुत्र अस्ति अस्ति पुत्रः क्रीडाङ्गणे अस्ति सम्यक् पुत्रः क्रीडाङ्गणे अस्ति इदानीं प्रश्नः उत्तरम् एकं प्रश्नवाक्यम् अनेकानि उत्तरवाक्यानि एकवारं शृणोतु बालकः कुत्र अस्ति बालकः विद्यालये अस्ति बालकः कार्यालये अस्ति बालकः गृहे अस्ति बालकः क्रीडाङ्गणे अस्ति बालकः मन्दिरे अस्ति बालकः वाटिकायाम् अस्ति बालकः नद्याम् अस्ति बालकः काश्याम् अस्ति बालकः मुम्बै नगरे अस्ति बालकः चेन्नै नगरे अस्ति बालकः भारतदेशे अस्ति बालकः अमेरिकादेशे अस्ति एवं एकं प्रश्नवाक्यम् अनेकानि उत्तरवाक्यानि पुस्तकं कुत्र अस्ति पुस्तकं स्यूते अस्ति पुस्तकं कपाटिकायाम् अस्ति पुस्तकं विद्यालये अस्ति पुस्तकं हस्ते अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति पुस्तकम् आपणे अस्ति पुस्तकम् आसन्दे अस्ति एवं फलं कुत्र अस्ति फलं वृक्षे अस्ति फलं हस्ते अस्ति फलं उत्पीठिकायाम् अस्ति फलं पाकशालायाम् अस्ति फलं आपणे अस्ति फलं वने अस्ति फलं वाटिकायाम् अस्ति एकं प्रश्नवाक्यम् अनेकानि उत्तरवाक्यानि कः वदति का वदति प्रयत्नं करोतु वदामि वदतु शर्मिला प्रश्न अहं पृच्छामि वा अस्तु पुस्तकं कुत्र अस्ति पुस्तकम् उत्पीठिकायां प्रश्नं वदतु पुस्तकं कुत्र अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति पुस्तकं कपाटिकायाम् अस्ति पुस्तकं कार्यालये अस्ति पुस्तकं ग्रन्थालये अस्ति पुस्तकं विद्यालये अस्ति पुस्तकं हस्ते अस्ति पुस्तकं स्यूते अस्ति धन्यवादः सम्यक् उत्तमम् डिम्पल् भगिनी पुत्रः कुत्र अस्ति पुत्रः विद्यालये अस्ति प्रश्नं वदतु पुत्रः कुत्र अस्ति पुत्रः विद्यालये अस्ति पुत्रः नद्याः अस्ति कूपी कूप्यां नदी नद्यां पुत्रः कार्यालये अस्ति पुत्रः पाठशाले अस्ति पुत्रः मन्दं वाटिका वाटिकायां पाठशाला पाठशालायां पुत्रः क्रीडते अस्ति क्रीडाङ्गणं क्रीडाङ्गणे पुत्रः क्रीडाङ्गणे अस्ति मुम्बै नगरं पुत्रः मुम्बै नगरे अस्ति पुस्तकः दिल्ल्यां नगरे अस्ति दिल्ल्यां देहल्याम् अस्ति सम्यक् उत्तमं सम्यक् माधवदास जननी कुत्र अस्ति जननी कुत्र अस्ति जननी वाटिकायाम् अस्ति जननी गृहे अस्ति जननी विद्यालये अस्ति जननी कार्यालये अस्ति जननी विमाने अस्ति जननी गृहे अस्ति जननी मंदिरे अस्ति जननी विमाने अस्ति पाकशाला देवालये अस्ति जननी पाठशालायाम् अस्ति जननी कार्यालये अस्ति देहली जननी देहल्यां नगरे अस्ति देहली नगरे देहल्याम् एकम् जननी देहल्याम् अस्ति
जननी मुंबई नगरे नगरे अस्ति। सम्यक्। भारतदेशः जननी भारतदेशे अस्ति। उत्तमम्। जनकराजदास प्रभुजी। प्रश्नं स्वीकरोतु। उपनेत्रं कुत्र अस्ति? वदतु, वदतु। उपनेत्र लेखनी कुत्र अस्ति? लेखनी उत्पेटिकायाम् अस्ति। उत्पीठिकायाम्। उत्पेटिकायाम् अस्ति। उत्पीठिकायाम्। उत्पीठिकायाम् अस्ति। लेखनी हस्ते अस्ति। लेखनी पेटिकायां स्यूते अस्ति। लेखनी स्यूते अस्ति। लेखनी आसन्दे अस्ति। लेखनी पेटिकायाम् अस्ति। लेखनी पुस्तके अस्ति। सम्यक्। लेखनी आपणः आपणे अस्ति। लेखनी विद्यालयः लेखनी विद्यालये अस्ति। लेखनी मन्दिरे अस्ति। लेखनी गृहे अस्ति। लेखनी कार्यालये अस्ति। सम्यक्, उत्तमम्। लेखनी कुत्र अस्ति? एकं प्रश्नवाक्यम्, अनेकानि उत्तरवाक्यानि। इदानीं विद्यालये किं किम् अस्ति? विद्यालये अध्यापकः अस्ति। अध्यापकः विद्यालये अस्ति। छात्रः विद्यालये अस्ति। सङ्गणकं विद्यालये अस्ति। लेखनी विद्यालये अस्ति। अङ्कनी विद्यालये अस्ति। पुस्तकं विद्यालये अस्ति। क्रीडाङ्गणं विद्यालये अस्ति। मन्दिरे किं किम् अस्ति? स्यूते किं किम् अस्ति? वदतु जनकराज। मन्दिरे जननी मन्दिरे अस्ति। जनकः मन्दिरे अस्ति। बालकः मन्दिरे अस्ति। पितामहः मन्दिरे अस्ति। पुत्री मन्दिरे अस्ति। गुरु भक्तः मन्दिरे अस्ति। गुरुः मन्दिरे अस्ति। सम्यक्। देवः मन्दिरे अस्ति। देवः मन्दिरे अस्ति। कृष्णः मन्दिरे अस्ति। सम्यक्, उत्तमम्। स्यूते किं किम् अस्ति? वदतु। स्यूते माधवदास वदतु। स्यूते किं किम् अस्ति? स्यूते लेखनी अस्ति। स्यूते धनराशि अस्ति। स्यूते अङ्कनी अस्ति। स्यूते कङ्कतम् अस्ति। स्यूते मापिका अस्ति। स्यूते पुस्तकम् अस्ति। स्यूते स्यूते मापिका अस्ति। स्यूते सम्यक् महोदय। स्यूते फलम् अस्ति। स्यूते फलम् अस्ति। स्यूते फलम् अस्ति। स्यूते और क्या हो सकता है? स्यूते पुस्तकम् अस्ति। सम्यक्, उत्तमम्। शर्मिला भगिनी, प्रश्न। कपाटिकायां किं किम् अस्ति? वदतु। कपाटिकायां किं किम् अस्ति? कपाटिकायां पुस्तकम् अस्ति। कपाटिकायां वस्त्रम् अस्ति। कपाटिकायाम् आभरणम् अस्ति। कपाटिकायां भोजनम् अस्ति। कपाटिकायां स्थालिका अस्ति। कपाटिकायां स्यूताः अस्ति। स्यूतः अस्ति। स्यूताः स्यूताः सन्ति।
कपाटिकायां चषकः अस्ति, कपाटिकायां चमसः अस्ति, कपाटिकायां देवः अस्ति। धन्यवाद। सम्यक्, उत्तमं। डिम्पल् भगिनी, उत्पीठिकायां किं किम् अस्ति? उत्पेटिकायां पुस्तकम् अस्ति। उत्पीठिकायाम् उत्पेटिकायां पुस्तकम् अस्ति। उत्पेटिकायां वस्त्रम् अस्ति। उत्पेटिकायां फलम् अस्ति। उत्पेटिकायां थालिका अस्ति। उत्पेटिकायां भोजनम् अस्ति। उत्पेटिकायां चषकः अस्ति। उत्पेटिकायां कूपी अस्ति। सम्यक्, उत्तमं। गायत्री भगिनी, पाकशालायां किं किम् अस्ति वदतु? पाठशालायां पाकशाला पाक मीनिंग भगिनी शाला, जननी भोजनं पचति, पाकशाला, पाकं करोति, पाकशाला। चषकः सारी भगिनी अस्ति, भोजनम् अस्ति, किं किम् अस्ति? पाकशालायां भोजनम् अस्ति। सही? पाकशाला। आं भगिनी वदतु, सम्यक् अस्ति। पाकशाला, जननी भोजनं पचति किल? हाँ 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 आं वदतु। पाकशालायां पाकशालायां हम्म, पाकशालायां किमस्ति? सारी भगिनी किम् अभवत् भगिनी? क्लेशः अस्ति वा? किमस्ति पाकशालायां? स्थालिकायां स्थालिका अस्ति। स्थालिका अस्ति। पाकशालायां स्थालिका अस्ति। पाकशालायां पाकशालायां स्थालिका अस्ति। पाकशालायां कूप्याम् अस्ति। कूपी अस्ति। कूपी सम्यक्। कूपी अस्ति। हाँ। पाकशालायां हस्ते अस्ति। पाकशालायां किं किम् अस्ति वदतु? पाकशालायां स्थालिका अस्ति, पाकशालायां कूपी अस्ति, पाकशालायां चषकः अस्ति, पाकशालायां वदतु। पाकशालायां कूपी अस्ति। पाकशालायां हस्ते अस्ति। भगिनी, पाकशालायां चषकः अस्ति, पाकशालायां जननी अस्ति, पाकशालायां भोजनम् अस्ति, पाकशालायां चमसः अस्ति। एवं वदतु। Actually, I am not able to understand the meaning, Bhagini. Sorry. चिन्ता नास्ति भगिनी, अहं पुनः वदामि। भोजनं पाकशालायाम् अस्ति, स्थालिका पाकशालायाम् अस्ति। सम्यक्? भोजनं कुत्र अस्ति? भोजनं पाकशालायाम् अस्ति। स्थालिका पाकशालायाम् अस्ति। चषकः पाकशालायाम् अस्ति। चमसः पाकशालायाम् अस्ति। जननी पाकशालायाम् अस्ति। दीपः पाकशालायाम् अस्ति। जलं पाकशालायाम् अस्ति। सम्यक्। इदानीम् अवगच्छति वा? सम्यक्। वाक्यं वदतु। किचन माताजी कृपया अनुवादः मास्तु। ओके। पुष्पं किं किं वदति? पुष्पं किं किम् अस्ति? पुष्पं अस्ते अस्ति। पुष्पं दर्व्याम् अस्ति। पुष्पं वने अस्ति। पुष्पं कृष्णचरणे अस्ति। पुष्पं गृहे अस्ति। पुष्पं वृक्षे अस्ति। पुष्पं वाटिकायाम् अस्ति। पुष्पं स्थालिकायाम् अस्ति। सम्यक्। प्रश्नः, पुष्पं कुत्र अस्ति? सम्यक्, उत्तमं भगिनि। सम्यक्। इदानीं स्पष्टं किल? उत्तमं। पुष्पं कुत्र अस्ति? जनकः कुत्र अस्ति? बालकः कुत्र अस्ति? मम गृहं कुत्र अस्ति? मम गृहं भारतदेशे
महाराष्ट्रराज्ये मुम्बैनगरे अस्ति। मम गृहं भारतदेशे महाराष्ट्रराज्ये मुम्बैनगरे अस्ति। माधवदास राजप्रभुजी, भवतः गृहं कुत्र अस्ति? मम गृहं भारतदेशे पश्चिम बंगाल राज्ये कोलकाता नगरे अस्ति। सम्यक्। कोलकाता नगरे कुत्र अस्ति? कोलकाता नगरे सेक्टर 5 स्थाने मध्ये। अस्ति। सम्यक्, उत्तमम्। जनकराजदास प्रभुजी, मम गृहं मुम्बैनगरे अस्ति। भवतः गृहं कुत्र अस्ति? मम गृहम् अमेरिकादेशे अस्ति। सम्यक्। मूलतः भारते कुत्र अस्ति? भारते कुत्र अस्ति? मम गृहं भारतदेशे राष्ट्रे राज्ये यानं नगरे अस्ति। सम्यक्। डिम्पल् भगिनी अस्ति, पृच्छतु, भवत्याः गृहं कुत्र अस्ति? मम गृहं भारतदेशे मध्यप्रदेश राज्ये ग्वालियर नगरे अस्ति। उत्तमं। डिम्पल् भगिनी प्रश्नं पृच्छतु। गायत्री भगिनी अस्ति, प्रश्नं पृच्छतु। भवत्याः गृहं कुत्र अस्ति? पृच्छतु। गायत्री भगिनी, भवत्याः नगरे कुत्र अस्ति? भवत्याः गृहं कुत्र अस्ति? भवत्याः गृहं कुत्र अस्ति? मम गृहं भारतदेशे तमिळुनाडुराज्ये चेन्नैनगरे अस्ति। सम्यक्। गायत्री भगिनी, अत्र शर्मिला भगिनी अस्ति, प्रश्नं पृच्छतु। शर्मिला भगिनी, भवत्याः गृहं कुत्र अस्ति? मम गृहं भारतदेशे महाराष्ट्र राज्ये कोल्हापुर नगरे अस्ति। शर्मिला भगिनी, जनकराज दास प्रभुजी अस्ति, पृच्छतु। जनक दास प्रभुजी, भवतः गृहं कुत्र अस्ति? मम गृहं भारतदेशे आंध्रप्रदेश राज्ये यानं नगरे अस्ति। माधवदास प्रभुजी अस्ति, जनकराज दास प्रभुजी, कृपया प्रश्नं पृच्छतु। माधवदास प्रभुजी, भवतः गृहं कुत्र अस्ति? जनकराज प्रभुजी, मम गृहं भारतदेशे पश्चिम बंगाल राज्ये कोलकाता नगरे अस्ति। उत्तमं, सम्यक्। स्पष्टं वा? आम्। उत्तमं भगिनी, सम्यक्। प्रश्नः अस्ति, क्लेशः अस्ति, कृपया पृच्छन्तु। एक प्रश्न। पृच्छतु। नद्यां नदी नद्यां, कूपी कूप्यां, जननी जनन्यां। when do we use nadyam jananyah nadyah जननी जनन्यः, नदी नद्यः। a difference Mataji, what is different? Nadyah nadyam is पंच नद्यः सन्ति। नदी अस्ति, पंच नद्यः सन्ति। जननी नद्याम् अस्ति, अर्थभेदः अस्ति किल? बहुवचनं। नद्यां स्थानवाचकं। नद्यां नद्याम् अस्ति, नदी नद्यः, अर्थभेदः अस्ति। अर्थः भिन्नः। like नदी नद्याः नाम गङ्गा। मीनः नद्याम् अस्ति। आम्, सम्यक्। पञ्चमीनः नद्यम् अस्ति। पञ्चमीनाः नद्यां सन्ति।
पञ्चमीनाः नद्यां सन्ति आं माताजि अवगच्छति वा? आम् शर्मिला भगिनी उक्तवती पञ्चपुस्तकानि स्यूते सन्ति, पञ्चलेखन्यः स्यूते सन्ति, शतछात्राः विद्यालये सन्ति, पठन्ति। सम्यक्? उत्तमं, सर्वे सम्यक् वदन्ति। उत्तमम्। अस्तु, शान्तिमन्त्रम् उक्त्वा समापयामः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। गृहे संस्कृतं वदन्ति वा? कः समयः? कृपया वदतु। भाषणं सोपानद्वयम् अस्ति, श्रवणं भाषणं। सम्भाषणस्य सोपानद्वयं किमस्ति? श्रवणं भाषणं। संस्कृतपठनस्य सोपानचतुष्टयं श्रवणं भाषणं पठनं लेखनं, सोपानचतुष्टयं। परन्तु भाषणस्य केवलं सोपानद्वयं, श्रवणं भाषणं। कृपया वदतु। संस्कृतं वदामि, संस्कृतम् अवगच्छामि, संस्कृतं जिह्वायां भवति। अस्तु अस्तु, समापयामः। धन्यवादः। धन्यवादः धन्यवादः माताजि। भगिनी। धन्यवादः हरे कृष्ण। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण।